त्यग्निरुषसश्चेकीतानो बोधिविप्रः पदवीः कवीनाम् पृथुपाजादेभयद्भिः समिद्धोपद्वारातमसो वह्निरावः प्रेद्वग्निर्वावृधे स्तोमेभिर्गीर्भिस्तो दृढाम् नमस्य मुक्थैः पूर्वीर्दस्य सन्दृतश्चकारः सन्दूतो अद्योजुषतो विलोके यज्ञर्मानुषेषु विक्ष्वा अपाङ्गर्भो मित्रऋतेन साधन् आहर्यतो जतः सान्वस्थादभूद्विप्रो हव्योमतीनाम् मित्रो अग्निर्भवति यत्समिद्धो मित्रो होतावरुणो जातवेदाः मित्रो अध्वर्युरीषिलोदमूना मित्रः सिन्धूनामुतपर्वतानाम् पादिप्रियम् रिपो अग्रम् पदम् वेः पादि जह्वश्चरणम् सूर्यस्य पादिनाभा सप्तशीर्षाणमग्निः पादि देवानामुपमादवृष्वः ऋभश्चक्रयीड्यम् चारुणामविश्वानि देवो वजुनानि विद्वान् ससर्म घृतवत्पदम् वेस्तदिदग्निरक्षत्य प्रयुच्छन् आयोनिमग्निर्घृतवन्तमस्थात् पृथुप्रगानमुसन्तमुशानः दीद्यानः सुचरऋष्वः पावकः पुनः पुनर्मातरानव्यासीकः सद्यो जातपोषधीभिर्ववक्षे यदि वर्धन्ति प्रस्वो घृतेन आप इव प्रपदा शुम्भमाना पुरुषदग्निः पित्रोरुपस्थे उदुष्टुतः समिधा यह्वो अद्योद्वर्ष्मम् दिवो अधिनाभा पृथिव्याः मित्रो अग्निरीड्यो मातरिष्वा दूतो वक्षद्यजथाय देवान् उदस्तम्भीत् समिधानाकवृष्वो अग्निर्भवन्नुत्तमो रोचनानाम् यदिमातरिष्वा गुहासन्तम् हव्यमाहम् समीधे इलामग्ने पुरुदंसम् सलिङ्गोश्वत्तमम् हवमानाय साध स्यान्नः सूनुस्तनयो विजामाग्ने साते सुमतिर्भूत्वस्मे प्रकारवो मनना वच्यमानादे भद्रीचीम् नयतदे वयन्ताः दक्षिणावाड्वाजिनी प्राच्येदिहविर्भरन्त्यग्नये घृताची आरोदसी अवृणाजायमानभुतप्ररिक्था अधनुप्रयुज्यो जिवश्चेदग्ने महिना पृथिव्या वच्यन्तान्ते वह्नायः सप्तजिह्वाः योश्चत्वा पृथिवी यज्ञियासो निहोतारम् साधयन्ते दमाय यदि विशोमानुषीर्देवयन्तीः प्रजस्वतीरीलते शुक्रमर्चिः महान् सधस्ते ध्रुवानिषत्तोऽन्तर्द्यावामाहीने हर्यमानः आस्क्रे सपत्नीः अजरे अमृक्ते सभर्दुघे पुरुघायस्य धेनु व्रताते अग्ने महतो महान्यवक्रत्वारोदसी आततन्थ त्वम् दूतो अभवो जायमानस्त्वम् नेता वृषभजर्षणीनाम् घृतस्य वाकेशिना योग्याभिर्घृतश्रुवारोहिता धुरिधिष्व अथावह देवान् देव विश्वान् सद्धरा गृह्णहि जातवेदः जिवस्थिता ते रुचयन्त रोगाकुशो विभातिरुभासि पूर्वीः अपोयदग्नमुसधग्वनेषु होतुर्मन्त्रस्य पनयन्त देवाः गुरौ वाजे अन्तरिक्षे मदन्ति दिवो वाजे रोचने सन्ति देवाः ऊमा वाये सुगवासो यजत्राये विरेरथ्यो अग्ने अश्वाः ऐभिरग्ने सरथम् याह्यर्वाङ्नानारथम् वा विभवो ह्यश्वाः
पत्नीवतस्त्रिंशतम् त्रींश्च देवानानुष्वधमावाहमादयस्व सहोदायस्य रोदसी चतुर्वीयज्ञम् यज्ञमभिवृधे गृह्णीतः प्राचीरध्वरेव कस्थतः सुमेके ऋतावरी ऋतजातस्य सत्ये विरामग्ने पुरुतम् संसलिङ्गो शश्वत्तमम् हवमानाय साध स्यान्नः सूनस्तनयो विजावाग्ने साधे सुमतिर्भूत्वस्मे भद्रम् नो अपि वातयमनाः हरिः प्रय आरुष्येति पृष्ठस्य धासेव मातरा विविशः सप्तवाणीः परीक्षिता पितरा सञ्चरेते प्रसस्राते दीर्घमायुः प्रयक्षे जिवक्षसोधेन वो विष्णो अश्वा देवीरातस्थो मधुमद्वहन्तीः ऋतस्य त्वा सदा शिक्षेमयन्तम् पर्येकाचरतिवर्तलिङ्गौः आसीमरोगः सुयमा भवन्तीः पतिश्चिकित्वा राजिविद्राजीनाम् प्रणीलपृष्ठो अधसस्य धासेस्तावासयत्पुरुधप्रादीकः महित्वाष्ट्रमूर्जयन्तीरजर्यंस्तभूयमानम् वहतो वहन्ति व्यङ्गेभिर्दिद्युदानः सधस्तनेकामिवरोदसी आविवेश जानन्ति विष्णो अरुषस्य सेवमुदभ्रद्रस्य शासने रणन्ति दिवोरुचः सुरुचो रोचमालाजिलाजेषाम् कन्या माही नागीः उतो पितृभ्याम् प्रविदानुघोषम् महो महद्भ्यामनयन्तसूषम् वृक्षाहयत्र परिधानभक्तोरणस्वम् धाम जरितुर्बभक्ष अध्वर्युभिः पञ्चभिः सप्तविप्राः प्रियम् रक्षन्ते निहितम् पदम् मे प्राञ्चो मदम् चक्षणो अजुर्या देवा देवानामनिव्रतागुः दैव्याहोदारा प्रथमाञ्जरञ्जे सप्तवृक्षासः स्वधया मदन्ति ऋतम् संसन्तऋतमित्तासुरणव्रतम् व्रतपादीध्यानाः वृषायन्ते महे अत्याय पूर्वीर्विष्णे चित्राय रश्मयः सुयामाः देवाहोदर्मन्त्रतरश्चिकित्वान्नो देवान् रोदसीजेहवक्षि वृक्षप्रायजोद्रविणः सुवाचः सुकेतव उषसो रेवदूषुः उदोचीदग्ने महिना पृथिव्याः कृतम् चिदेरसम् महेदसस्य इलामग्ने पुरुतम् संसलिङ्गो शश्वत्तमम् हवमानाय साध स्यान्नः सूनुस्तनयो विजावाग्ने साते सुमतिर्भूत्वस्मे अञ्जन्ति त्वामध्वरे देवयन्तो वनस्पते मधुना दैव्येन यदूर्ध्वस्तिष्ठाद्रविलेखदत्ताद्यद्वाक्षयो मातुरस्या उपस्थे समिद्धस्य श्रयमानः पुरस्ताद्ब्रह्मवन्मानो अजरम् सुवीरम् हारे अस्मदमतिम् बाधमानमुच्छ्रायस्व महते सौभागाय उच्छ्रायस्व वनस्पते वर्ष्मन् पृथिव्या अधि सुमेधे मीयमानो वच्चोधा यज्ञवाहसे युवा सुवासाः परिवेतागात्समुश्रेयान् भवति जायमानः तम् धीरासः कवचमुन्नयन्ति स्वाध्यो ओ मनसा देवयन्ताः जातो जायते सुदिनत्वे अह्नान् सवर्या विदथे वर्धमानः पुनन्ति धीरा अपसो मनीषा देवया विप्रबुदीयर्तिवाचम् यान्वो नगो देवयन्तो निमिम्युर्वनस्पते स्वधीतिर्वा तदक्ष ते देवासस्वरमस्तस्थिवांसः प्रजावदस्मे दीधिषन्तु रत्नम्
ये विघ्नासो अधिक्षविनिमीतासो यतश्रूचः येनो व्यन्तु वार्यम् देवत्राक्षेत्रसाधसः आदित्या रुद्रावसवः सुनीचाद्य वाक्षामा पृथिवी अन्तरिक्षम् सजोषसो यज्ञमवन्तु देवा ऊर्ध्वम् कृण्वन्त्वध्वरस्य केतुम् हंसायैवश्रेणिशो यथा नाः शुक्रावसानाः स्वरवो नागुः उन्नीयमानाः कविभिः परस्ताः देवा देवानामपि यन्ति पाथाः शृङ्गाणीवे शृङ्गिणाम् सन्ददृश्ये जडालवन्तः स्वरावः पृथिव्याम् वाहद्भिर्वा विहमे शोषमाना अस्माकवन्तु प्रथनाद्येषु वनस्पते शतवल्सो विरोहजगस्रवल्सा विभयम् रूहेम यन्त्वा वयम् स्वधीतिस्तेजमानः प्रणिनाय महते सौभगाय सखायस्त्वामृमहे देवम् मत्ता सभूतये अपान्नपादम् सुभगम् सुदीदिम् सुप्रदोर्तिममेहसम् कायमानो वनात्वम् यन्मातृरजगन्नपः न दत्ते अग्ने प्रमृषे निवर्तनम् यद्दूरे सन्निहाभवः अतिदृष्टम् वक्षिता दैव सुमना असि प्राण्ये यन्ति पर्यन्य आसते येषाम् सख्ये असि श्रुतः जीवाम् समधिसृतः स्वदीरति सश्चताः अन्वीमविन्दन्निचिरासो अद्रुहोत्सु सिंहमिव श्रुतम् ससृवाम् समिपद्मनाग्निमिच्छातिरोहितम् हैनम् अयन्मातरिष्वा परावतो देवेभ्यो मथितम् परि तम् पामर्ता अगृभ्रत देवेभ्यो हव्यवाहन निःस्वान्यद्यज्ञाभिपासि मानुषतभक्तत्वाय विष्ट्य तद्भद्रम् तव दंसनापाकाय चिच्छतयति त्वायज्ञे पशवः समासते समिद्धमपि सर्वरे आजुहोता स्वध्वरम् क्षीरम् पावकसोजिषम् आसुम् दूतमजिरम् रत्नमीड्यम् सृष्टिदेवम् स पर्यत त्रीणि सदा त्रिसहस्राण्यग्निम् त्रंसश्च देवानवचासपर्यन् औक्षन् हृदैरस्त्रीणन् बर्हिरस्मादिद्धोतारण्यसादयन्त त्वामग्ने मनीषिणः सम्राजम् चर्षणीनाम् देवम् मत्ता सयुन्धते समध्वरे त्वाम् यज्ञेष्वृत्युजमग्ने होतारमीलते गोपालतस्य दीदिः स्वेदमे सखायस्ते तदा सति समिधा जातवेदसे सो अग्ने धत्ते सुवीर्यम् सपुष्यति स केतुरध्वराणामग्निर्देवेभिरागमत् अञ्जानः सप्तहोत्रेभिर्हविष्माके प्रहोत्रे पूर्व्यम् वचोऽग्नये भरता बृहत् विपाम् ज्योतिंषि बिभ्रतेन वेधसे अग्निम् वर्धन्तु नो गिरो यथो जायत मुख्याः महे वाजाय द्रवीणाय दर्शतः अग्ने यजुष्टो अध्वरे देवान् देवयते यज होता मन्त्रो विराजस्य तिसृधाः स नः पावकदीर्यज्युमदस्मे सुवीर्यम् भवास्तोत्रभ्यो अन्तमस्वस्तये तम् त्वा विप्रा विपञ्जवो जागृवाम् सस्समिन्धते अव्यवाहममर्त्यम् सहोवृधम् अग्निर्होता पुरोहितोद्भरस्य विचर्षणिः सवेदयज्ञमानुषक् सव्यवालमर्त्यपुसिग्दूतश्च नोहितः अग्निर्धिया समन्वति अग्निर्धिया स चेदति केतुर्यज्ञस्य पूर्व्यः अर्थाम् ह्यस्य धरणि अग्निम् सूनम् सरश्रुतम् सरसो जातवेदसम्
वह्निम् देवा गृह्णवत ताभ्यः पुरजेत विशामग्निर्मानुषीणाम् तूर्णीरथः स्वदानवाः साह्वान् विश्वा अभियुजः क्रतुर्देवानामवृक्तः अग्निस्तु विश्रवस्तमः अभिप्रजाम् शिवाः सादास्वान् तस्मोदिमत्याः क्षयम् पावकसो दिशः परिविश्वादिसुधीताग्नेरस्य ममन्माभिः विप्रासो जातवेदसः अग्ने विश्वानिवार्यावाजेषु सनिषामहे त्वे देवासयेरीरे इन्द्राग्नि आगतम् सुतम् गीर्भिर्नभो वरेण्यम् अस्य वातम् धिजेषिता इन्द्राग्नि जरितुः सजा यज्ञो जीगाति चेतनः अजापादमिमम् सुतम् इन्द्रमग्निम् कविच्छदा यज्ञस्य जूत्यावृणे ता सोमस्येहतृम् पताम् दोषावृत्रहणाहुवे सजित्वा नापराजिता इन्द्राग्नि वाजसातमा प्रवामर्चम् जुक्षिनो नीधाविदो जरिताराः इन्द्राग्निलिष आवृणे इन्द्राग्निरपतिम् पुरो दासपत्नीरधूनुतम् साकमेकेन कर्मणा इन्द्राग्नि अपसस्पर्युमप्रयन्ति धीतजाः ऋतस्य पथ्या आनु इन्द्राग्नेतभिषाणीवाम् सधस्तानि प्रयांसि च युवोरप्तूर्यम् हितम् इन्द्राग्निरोचनादिवः परिवाजेषु भूषतः तद्वाम् चेदिप्रवीर्यम् प्रमो देवायाज्ञये वरिष्ठमर्चास्मै गमद्देवेभिरासनो यजिष्ठो बर्हिरासदत् ऋतवाजस्य रोदसी दक्षम् सचन्दभूतयाः अभिष्मम् दस्तमीरते तम् स निष्यन्तो वासे सजन्ता विप्रजेषाम् स यज्ञानामथारिणः अग्निम् तम्बोदुपस्य ददातायो वनीतामघम् स नः शर्माणि रीतयेऽग्निर्यच्छतु सन्तमा यतो नः पृष्णमद्वसु दिविक्षिजिभ्यो अप्स्वा धीतिवाम् समुपूर्व्यम् वस्वीभिरस्य धीतिभिः कृत्वा न अग्निमिन्धते होतारम् विस्पतिम् विशाम् उत नो ब्रह्मन्न विषमुक्थेषु देवहूतमः शन्नः सोचामरुद्धृतोऽग्ने सहस्रसातमः नूनोदास्तु सहस्रभत्तोकमत्पुष्टिमद्वसु जुमदग्ने सुवीर्यम् वरिष्ठमनुपक्षितम् आहोता मन्द्रो विदधान्यस्थात् सद्यो यज्वा कपितमस्य वेधाः विद्युद्रदः सहसस्पुत्रो अग्निः सोचिष्के स पृथिव्याम् वाजो अश्रेत् अजामि ते नमभुक्तिम् जुषस्वरुता वस्तुभ्यम् चेतते सहस्वः विद्वान् आवक्षिविदुषो निषत्सि मध्या बर्हिरूतये यजत्र द्रवदान्त उषसा वाजयन्ती अग्ने वादस्य पथ्याभिरच्छ यत्सीमञ्जन्ति पूर्णम् हविर्भिरा बन्धुरेव तस्थचर्दुरोणे मित्रश्चतुभ्यम् वरुणः सहस्वोऽग्ने विश्वे मरुतः सुम्नवर्चन् यच्छोजुषा सहतस्पुत्र तिष्ठा अभिक्षिते प्रथयन् सूर्यो नृन् भयन्ते अद्य रिमाहि काममुत्तानहस्तानमसोपसद्य यज्येष्ठेन मनसा यक्षिदेवानश्रेधतामन्मना विप्रो अग्ने त्वद्धिपुत्रसहसो विपूर्वीर्देवः स्वयम् द्यूतयो विवाजाः त्वम् देहि सहस्रणम् रजन्नो द्रोघेन वचसा सत्यमग्ने तुभ्यम् दक्षकविक्रतो जानीमादेव वक्तासो अध्वरे अकर्म
त्वम् विश्वस्य सुरथस्य बोधि सर्वम् तदग्ने अमृतस्वदेह विपाच सा पृथुनासो सूचानो बाधस्वद्विषो रक्षसो अमीवाः सुशर्माणो बृहदः शर्माणि स्यामग्नेरहम् सुभवस्य प्रणीतौ त्वन्नो अस्यावुषसो व्योष्टौ त्वम् सूरमुदिते बोधिगोपाः जन्मेव नित्यम् तनयञ्जुषस्वस्तोमम् मे अग्ने धन्वा सुजात त्वम् ऋचक्षा वृषभानुपूर्वे कृष्णास्वग्ने अरुषो विभाहि वसोनेषि च पर्षिजात्यम् हः कृधीनो राजवुसिजो जविष्ठ अशालो अग्ने वृषभो दीदेहि पुरो विश्वाः सौभगासम् जिगीवान् यज्ञस्य नेता प्रथमस्य पायोज्जातवेदो बृहदः सुप्रणीते अच्छिद्धा सर्वजरितः पुरूणि देवाङ्गच्छादीद्यानः सुमेधाः तथो न तस्मिरभिवक्षिवाजमग्ने त्वम् रोदसीनः सुमेके रमीपजमृगभजिन्भवाजानग्ने त्वम् रोदसीनः सुदोघे एवे भद्देव सुरुचारुचानो मानो मर्तस्य दुर्मतिः परिष्ठात् इलामग्ने पुरुदम् संसनिङ्गोश्वत्तमम् नवमानाय साध स्यान्नः सूनस्तनयो विजावाग्ने साते सुमतिर्भूवत्वस्मे अयमग्निः सुवीर्यस्येसे महः सौभागस्य राजयीशे स्वपत्यस्य गोमदयीशे वृत्रहतानाम् इमम् न नो मरुतस्तश्च तावृथम् यस्मिन् राजस्य वृधासः अभिये सन्ति पृतनासु दूढ्यो विश्वाः शत्रुमादभुः स त्वन्नो राजस्यीहिमीढ्वो अग्ने सुवीर्यस्य तुवेद्यम् न वरिष्ठस्य प्रजावातो न वीवस्य सुष्मिनाः चक्रिर्यो विश्वाभुवनाभिसासहिश्चक्रिर्देवेष्वादुवाः देवेषु यदता सुवीर्यासंस उत नृणाम् मानो अग्ने मातये मा वीरतायैरीरथः मा गोदायैदहतस्वक्रमानिजे भद्रेषाम् स्याकृधि सद्धिवाजस्य सुभगः प्रजापतोऽग्ने बृहतो अध्वरे सम्राजा भूयसा सृजमयो भुनातु विद्युम् नयसस्वता समिध्यमानः प्रथमानुधर्मासमक्तुभिरज्यते विश्ववारः सोतिष्के सोघृतनिर्निपावकः सुयज्ञो अग्निर्यजथाय देवान् यथा गोत्रमग्ने पृथिव्या यथा दिवो जातवेदस्ति विद्वान् देवानेन हविषा यक्षिदेवान् मनुष्यद्यज्ञम् प्रतिरेव मद्य त्रीण्यायूंषितव जातवेदस्तिस्र आजानीरुषसस्ते अग्ने ताभिर्देवानामवो यक्षि विद्वानथा भवयजमानाय संयोः अग्निम् सुदीतिम् सुदृशम् गृह्णन्तो नमस्यामस्तेड्यम् जातवेदः त्वाम् दूतमरतिम् यवाहम् देवा गृह्णन्नमृतस्य नाभिम् यश्चोदापूर्वो अग्नेयजीयान्विता च सत्ता स्वधया च शम्भुः तस्यानुधर्मप्रयाजाति विद्वोधानोधाध्वरम् देववीतौ भवानो अग्ने सुमनावुपेतौ सखेव सख्ये पितरेव साधुः रुद्रो भिक्षितयोजनानाम् प्रतिप्रतीचिर्बृहदादरादीः तपोष्वग्ने अन्तराम् अमित्रान्तपाशम् समरारुषः परस्य तपोवसो जिगितानो अजित्तान्विते तिष्ठन्तामजरा अजासाः युध्मेनाग्न इच्छमानो घृतेन जुहोमि हव्यम् तरसे बलाय
यावदीशे ब्रह्मणा वन्दमान इमाम् धियम् सदसेयाय देवीम् उच्छोदिषा सहदस्पुत्रस्तुतो बृहद्वयस्य समानेषु धेहि देवदग्ने विश्वामित्रेषु संयोन्मन्मृज्वाते तन्वा अम्भूरि कृत्वा कृधिरत्नम् सुसमितर्धनानाम् सखेदग्ने भवसि यत्समिद्धः स्तोतर्दूरोणे सुभगस्य देवस्यप्राकलस्राददिशे वपुंषि अग्निम् होतारम् प्रवीणे वियेधे कृत्सम् कविम् विश्वविदममूलम् स नो यक्षद्देवता तायजीयान् राजे वाजाय वनते मघानि प्रते अग्ने हविष्मदीमि यर्म्यच्छा सद्युम्नाम् राजिनीम् घृताचीम् दक्षिणिद्देवतादिमुरानः सम्भ्रातिभिर्वसुभिर्यज्ञमश्रेत् सदेजीयसा मनसात्पोत उत शिक्षस्वपत्यस्य शिक्षोः अग्ने राजोनृतमस्य प्रभूतौ भूयामते सुष्ठुतयश्च वस्वाः भूरे निहित्वेदधिरे अनीकाग्ने देवस्य गज्जभोजनासः सावाहमेवराजिम् जविष्ठसद्धो यदर्जदिव्यम् यजासि यत्त्वा होतारमनजन् विजेधे निषादयन्तो यथाय देवाः सत्त्वन्नो अग्ने विजयभोज्यतिस्रवांसि देहिनस्तनूषु अग्निमुषतमस्विना दधिक्राम् ज्योष्टिषो देवह्निरुक्तैः सुज्योतिषो न शृण्वन्तु देवाः सजोषसो अध्वरम् वावसानाः अग्ने त्रिदेवाजीनात्रिषधस्तातिस्रस्ते जिह्वाऋतजातपूर्वीः तिस्रभूते तन्वो देववातास्ताभिर्नः पाहि गिरो अप्रायुच्छन् अग्ने भूरि नितव जातवेदो देवस्वधा गोमृतस्य नाम याश्च मायामायिनाम् विश्वमिन्वत्वे पूर्वीः सन्दधः पृष्ठबन्धो अग्निर्नेता भगायि वक्षितीनाम् देवीनाम् देवऋतुपारुता वा सवृत्रः सनयो विश्वमेधाः परिषद्विश्वादिदुरिता गृणन्तम् अधिग्रामग्निमुषसम् च देवीम् बृहस्पतिम् सवितारम् च देवम् अश्विनाः मित्रावरुणा भगम् च वसून् रुद्राम् आदित्या इह भूवे इमन्नो यज्ञममृतेषु देहि वाहव्या जातवेदो जुषस्व स्तोकानामग्ने मेधसो घृतस्य होतः प्रासानः प्रथमो निषद्य घृतवन्तः पावकते स्तोकाश्चोदन्ति मेधसः स्वधर्मम् देववीतये श्रेष्ठम् नो देहि वार्यम् तुभ्यम् स्तोकाघृतश्चितोऽग्ने विप्राय सन्त्य ऋषिश्रेष्ठः समिध्यसे यज्ञस्य प्रापिता भव तुभ्यम् श्चोदम् च ध्रिगो सजीवस्तोकासो अग्ने मेधसो घृतस्य कविशस्तो बृहता भानुनागाः हव्याजूषस्वमेधिर ओजिष्ठन्ते मध्यतो मेधमुद्धृतम् प्रते वयम् ददामहे चोदन्ति देवसो स्तोका अधिक्वचिप्रतिदान् देवसोभिः अयम् सो अग्निर्यस्मिन् सोममिन्द्रः सुतम् दधे जठरे वावसानः सहस्रिणम् वाजमत्यन्न सप्तिम् स समान् संस्तूयेयादवेदः अग्ने यत्ते दिविवर्तः पृथिव्याम् यदोषधीर्ष्वप्साय जत्र येनान्तरिक्षमुर्वा तदन्धत्वेषस्य भाररन्नवो निरक्षाः अग्ने दिवो अन्नमच्छा जिगास्यच्छा देवामोदिषे धिष्ण्याये
यारोचने परस्तात् सूर्यस्य याश्चापस्तादुपतिष्ठन्तापाः पुरीष्यासो अग्नयः प्रावणेभिः सजोषसः जुषन्ताम् यज्ञमद्रुहो नवीवायुषो महीः इलामग्ने पुरुदम् संसलिङ्गोः सस्वत्तमम् हवमानाय साध स्यान्नः सूनुस्तनयो विजावाग्ने साते सुमतिर्भूत्वस्मे निर्मासितः सुधीत आसधस्ते युवा कविरद्धरस्य प्रणेता जूर्यस्वग्निरजरो वरेष्वत्रा दधे अमृतम् जातवेदाः अमन्थिष्टाम् भारतारेव दग्निम् देवश्रवा देवमातः सुरक्षम् अग्ने विपस्य विगताभिराजेषाम् नो नेता भवतादनुद्यून् दशक्षिपः पूर्व्यम् सीमयी जनान् सुजातम् मातृषु प्रियम् अग्निम् स्तूहि देव पातम् देवस्रवो योजना नाम सद्वसी नीत्वा दधेवरा पृथिव्यायिलायास्पदे सूदिनत्वे अह्नाम् दृढत्वत्याम् मानूढापयायाम् सरस्वत्याम् एव दग्ने दिदीः इलामग्ने पुरुदम् संसलिङ्गोः सस्वत्तमम् हवमानाय साध स्यान्नः सूनुस्तनयो विजावाग्ने साते सुमतिर्भूत्वस्मे अग्ने सहस्वपृतन अभिमातीरपास्य दुष्टरस्तरन्नरातीर्वर्चोधायज्ञवाहसे अग्नजिलासमिध्यसे भीतिहोत्रो अमत्यः जुषस्य सूनो अध्वरम् अग्नेर्जुम्नेन जागृभे सहसः सूनबाहुत येदम् बर्हिः स मम अग्ने विश्वेभिरग्निभिर्देवेभिर्महयागिराः यज्ञेषु यवूचाजवाः अग्ने दादासुषे रजम् वीरवन्तम् परीनसम् शिशीहिनः सूनुमताः अग्ने दिवः सूनुरसि प्रचेतास्तना पृथिव्या उत विश्ववेदाः पृथग्देवा इहयजाजिगित्वः अग्निः स नोति वीर्याणि विद्वान् स नो दिवाजममृताय भूषन् स नो देवा ये हवः पुरुक्षो अग्निर्द्या वा पृथिवी विश्वजन्ये आभादिदेवी अमृते अमूरः क्षयन्वाजैः पुरश्चन्द्रो नमोभिः अग्नयन्द्रश्च दासुषो दुरोणे सुतावसो यज्ञमिहोपजातम् अमर्धन्ता सोमपेयाय देवा अग्नेः अपाम् समिध्यसे दुरोणे नित्यः सूनो सहसो जातवेदः सधस्तानि महयमानभूती वैश्वानरम् मनसाग्निम् निजाय्याः हविष्मन्तो अनुषत्यम् स्वर्विदम् सुदानम् देवम् रथिरम् वासूजवो गीर्भिरण्वम् कूशिकासो हवामहे तम् शुभ्रमग्निमवसे हवामहे वैश्वानरम् मातरिश्वानमुख्यम् बृहस्पतिमनूरो देवतादये विप्रम् श्रोतारमतिथिम् रघुष्यतम् अश्वो न क्रन्दम् जनेभिः समिध्यसे वैश्वानरः कूशिकेभिर्युगे युगे स नो अग्निः सुवीर्यम् स्वस्यम् दधातुरत्नमृतेषु जाग्रीभिः प्रयम् दुवाजास्तवीषीभिरग्रयः शुभे संविश्लाः पृषदीरयुक्षत बृहवृक्षो मरुतो विश्ववेदसः प्रवेपयन्ति पर्वताम् अदाभ्याः अग्निश्रियो मरुतो विश्वकृष्टजात्वेषमुग्रमवजीमहे वयम् ते स्वारिनो रुद्र्या वर्षणिर्निजः सिंहानहेषक्रतमः सुदानवः रातम् गणम् गणम् सुस्वस्तिभिरग्नेर्भामम् मरुतामोजयीमहे
वृषदस्मासो अनवभ्ररादसो गन्तारो यज्ञम् विदधेषु धीराः अग्निरस्मि जन्मना जातवेदा घृतम् मे चक्षुरमृतम् आसन् अर्कस्त्रिधादूरजसो विमानोजस्रो घर्मो हविरस्मि नाम त्रिभिः पवित्रैरपूपोध्या अर्कम् घृतामतिम् ज्योतिरणप्रजानन् वर्षिष्ठम् रत्नमकृतस्वधाभिरादित्या वा पृथिवी पर्यपश्यत् शतधारमुत्समक्षीयमानम् विपश्चितम् पितरम् भक्तानाम् मेलिम् वदन्तम् पित्रोरुपस्थेतम् रोदसी विवृतम् सत्यवाचम् प्रभोवाजा अभिद्यवो हविष्मन्तो घृताच्च देवाञ्जीगादिसम् नयुः ईळे अग्निम् विपश्चितम् गिरायज्ञस्य साधनम् सृष्टिवानम् धितावानम् अग्ने सकेमते भयम् यमम् देवस्य वाजिनाः अतिद्वेषाम् सितरेम समिध्यमानोऽध्वरे एग्निः पावकयेभ्यः श्रोजिष्के सस्तमीमहे पृथुपाजा अमत्यो घृतनिम् निक्स्वाहुतः अग्निर्यज्ञस्य हव्यवाड् तम् समाधो यतस्रोजयिच्छा धिया यज्ञवन्तः आचक्रुरग्निमूतये होता देवो अमत्यः पुरस्तादेति मायया विदधानि प्रचोदयन् वाजीवाजेषु धीयते ध्वरेषु प्रणीयते विप्रो यज्ञस्य साधनः धिया चक्रे वरेण्यो भूतानाम् गर्भमादधे यक्षस्य पितरम् तना नीत्वा दधे वरेण्यम् दक्षस्येन सहस्कृता अग्ने सुदीर्मुषिकम् अग्निम् यन्तुरमप्तुरमृतस्य योगे वरुषाः निर्प्रावादीः समिन्धते ऊर्जोनपातमध्वरेदीः दिवाम् समुपद्यवि अग्निमीले कविक्रतुम् ईरेण्यो नमस्य स्थिरस्तमाम् सिदर्शतः समग्निरिध्यते वृषा वृषो अग्निः समिध्यते श्वोनदेः भवाहनः तम् हविष्मम् दयीलते वृषणन्त्वा वयम् वृषम् वृषणः समीधीमहि अग्ने दीद्यतम् बृहत् अग्ने जुरस्व नो हविः पूरोडासम् जातवेदः भातः सा वेधीयावसो पुरोला अग्ने पचतस्तुभ्यम् वाघा परिष्कृतः मञ्जूषस्व यविष्ट्य अग्ने वीहिपूरोला समाहूतम् तिरो अन्ध्यम् सरासः सूरस्य ध्वरे हितः माध्यम् दिने सवने जातवेदः पुरोडासा विहकवेजुषस्व अग्ने यह्वस्य तव भागधेयम् न प्रमीणन्ति विदधेषु धीराः अग्ने तृतीये सवनेहि कालीडः पुरोडासम् सहसः सूनवाहूतम् अथा देवेष्वध्वरम् विपन्यजाधारत्रवन्तममृतेषु जाग्रीविम् अग्ने वृधानाहूतिम् पुरोडासम् जातवेदः जुषस्व तिरो अन्यम् अस्तीतमधिमन्तरमस्ति प्रजननम् कृतम् एताम् विस्पत्रीमाभराग्निम् मन्थामपूर्वधा अरण्योर्निहितो जातवेदा गर्भाजि वसुधीतो गर्भिणीषु जिवेदि वैड्यो जागृबद्भिर्हविष्मद्भिर्मनुष्येभिरग्निः उत्तारायामवभराचिकित्वान् सद्यः प्रवीताभृषणम् जजान अरुषस्तु पौरुष तस्य पाजगिलायास्पुत्रो भजुने जनिष्ठ इलायास्त्वापते भयम् नाभा पृथिव्या अधि जातवेदो निधि मह्यग्ने हव्याय वोढवे
मन्थदानरः कविमद्वयन्तम् प्रचेतसममृतम् सुप्रतीकम् यज्ञस्य केतुम् प्रथमम् पुरस्तादग्निम् न रोजनयता सुसेवम् यदि मन्थन्ति बाहुभिर्विरोचते स्वरवाद्य ऋषोपनेष्वा चित्रो न यावन्नश्विनोरनिवृतः परिवृणत्यस्मनस्तृणादहन् जातो अग्निरोचते चेकीतानो भाजी विप्रः कविशस्तः सुदानुः यम् देवासकीर्यम् विश्वमिदम् हव्यवाहमदधुरध्वरेषु सीदहोदस्वमो लोके चिकित्वा साधया यज्ञम् सुकृतस्य योनौ देवावीर्देवान् हविषाय जास्यग्ने बृहद्यजमाने वयोधाः कृणोत धूमम् वृषणम् सखायोश्रेधन्तयितनवाजमच्छ अयमग्निः प्रेतनाशात् सुवीरोजेन देवासो असहन्तदस्यून् अयम् तेजो निर्ऋत्विजो यतो जातो अरोजथाः तम् जानन्नग्नासीदाथानो वर्धया गिराः तनो न पादुच्यते गर्भ आसुरो न राशंसो भवति यद्विजायते मातरिश्वायदमीमीतमातरिवातस्य सर्गो अभवत्सरीमणि सुनिर्मथा निर्मथितः सुनिधानिहितः कविः अग्ने स्वध्वरागेणुदेवान् देवयते यजा अजीजनन्नमृतम् मत्यासो श्रेमाणम् तरणिम् वेरुजम्भम् दशस्वसारो अग्रवस्वमीतिः पुमांसम् जातमभिसंरभन्ते सप्तहो दासनकातरोचत मातुरुपस्थे यतसो चतुधनि अनिमेषति सुरनो दिवे दिवे यतसूरस्य जठरादजायत अमित्रायुधो मरुतामिव प्रजा प्रथमजा ब्रह्मणो विश्वविद्विदुः युम्नवद्ब्रह्म कुशिका सयेरि रजकये कोतमे अग्निम् समीधिरे यदद्यत्वा प्रयति यज्ञे अस्मिन् होतश्चिकित्वा व्रीडीमहेह ध्रुवमाया ध्रुवमुदासमिष्टाः प्रजानन् विद्वा उपायायि सोमम् भद्रम् नो अभिवादयमनाः ओ